श्रीगणेशारदा गुरुभ्यो नमः गुरुभ्यो नमः हरः ॐ हरः ओ अथ राहुग्रहावाहनम् कया कयानश्चित्र इत्यस्य मन्त्रस्य

राहुग्रहप्रसादसिद्ध्यर्थे राहुग्रहाराधने जपे विनियोगः यजमानस्य सर्वरोगपरिहारद्वारा अधिदेवता प्रत्यधिदेवता सहिता राहुग्रहप्रसादसिद्ध्यर्थे राहुग्रहाराधने जपे विनियोगः यजमानस्य सर्वरोगपरिहारद्वारा अधिदेवता राहुग्रहप्रसादसिद्ध्यन्ते राहुग्रहाराजने जे कयानः अङ्गुष्टाभ्याम् नमः कया अङ्गुष्टाभ्याम् नमः कयानः अङ्गुष्ठाभ्याम् नमः चित्र आभूवत् तर्जनीभ्याम् नमः चित्र आभूवत् तर्जनीभ्याम् नमः ऊती मध्यमाभ्याम् नमः ऊते ऊते मध्यमाभ्याम् नमः सदा वृधः अनामिकाभ्यां नमः सदा वृधः अनामिकाभ्यां नमः सदा वृदः

ृष्ठाभ्यां कयानः हृदयाय नमः चित्र आभूवत् शिरसे स्वाहा चित्र आभूवत् शिरसे शिरसे स्वाहा स्वाहूती शिखायैव षट् खायै वसत ओतेखायै वसत सदा वृधः कवचायहुं सदा वृधः कवचायहुं सदा वृधः कवचायहुं सखा नेत्रत्रयाय वौषट सखा नेत्रत्रयाय वौषट सखा नेत्रत्रयाय वौषट कया शचिष्टया वृता

पैठीनसोबर्बरदेशजातः शूर्पासन सिंहघतस्य धूम्रः पैठीनसोगर् वरदेशजातः शूर्पासन वरदेशजातः शूर्पासन सिंहगतस्य धूम्रः पैठीन सोबर्भरदेश जातः शूर्पासन सिंहगतस्य धूम्रः पैठिन सोभर्भरदेश जातस्य शूर्पासन सिंहगतस्य धूम्रः पैठिन सोगर् भरदेश जातः शोर्वासनसिंहगदस्स धूम्रः याम्याननो नैरुतदिक् वरप्रदशूलसचर्मखड्गः याम्यानो नैरुतदिक् कराळो धि कराळो वरप्रदशोलसचर्म खड्गः नीलाम्बरो नीलवपुः किरीटी कराळवक्त्र करवाळशूली नीलाम्बरो नीलवपुः किरीटे कराळवक्त्र करवाळशूले वीरापो किरीटे कराळवत्र करवाळशूले चतुर्भुजश्चर्मधरश्च राहुः सिंहासनस्थो वरदोस्तु मह्यम् चतुर्भुजश्चर्मधरश्च राहु सिंहासनस्तो वरदोस्तु मह्यं चतुर्भुजश्चर्मधरश्च दाहु सिंहासनस्तो वरदोस्तु मह्यं कया नश्चित्र आभुवदूती सदा वृधः सखा कयानश्चित्र आभुवधूते सदा वृधः सखा कयानश्चित्र आभुवधूते सदा वृधः सखा कयानश्चित्र आभुवदूते सदा वृधः सखा कयानश्चि भुवदूते सदा वृधः सखा कयानश्चित्रः भुवदूते सदा वृधः सखा कयाशचिष्टया वृता कया सचिष्टया वृता कयाशचिष्टया वृता कयाशचिष्टया वृता या चेष्टया वृता प्रयाशचेष्टया वृता आयङ्गौ पृश्निरक्रमेदशनन् मातरं पुनः आयङ्गौ पृश्निरक्रमेदशनन् मातरं पुनः आयङ्गौ मातरं पुनः पितरं च प्रयन्तु वः पितरं च प्रयन्तु वः पितरं च प्रयन्तु वः पितरं च प्रयन्तु पितरं च प्रयन्तु पितरं च प्रयं यत् ते देवे निरृतिरा बबन्धदामग्रीवा स्वविचर्त्यम् यत्ते देवे निरृतिरा बबन्धदामग्रीव स्वविचर्त्यम् इदं ते तद्विश्याम्यायुषो न मद्यादथा जीवः पितुमद्धि प्रमुक्तः इदं ते तद्विश्याम्यायुषो न ्यादथा जीवः पितुमध्यप्रमुक्तः इदं ते तद्विश्याम्यायुषो नमध्यादथा जीवः पितुमध्यप्रमुक्तः इदं ते तद्विश्याम्यायुषो नमध्यादथा जीवः पितुमध्यप्रमुक्तः

पत्ने पुत्र परिवार पत्नीपुत्रपरिवारसमेतं सर्वालङ्कारभूषितम् सूर्यग्रहस्य निर्वृतिदिग्भागे शूर्पाकारमण्डले माशदान्यस्यो भगवन्तम् युधम् वाहनम् पत्नी पुत्रपरिवारसमेतम् सर्वालङ्कारभूषितम् अधिदेवता प्रत्यधिदेवता सहितम् सूर्यग्रहस्य निर्वृतिदिग्भागे शूर्पाकारमण्डले श्वाशधान्यस्योपरि भगवन्तम् ताऊम साङ्गं सआयुधं सा सवाहनं सा सशक्तिं पत्नी पुत्र परिवार समेतं सर्वालंकारभूषितं अतिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य निरुद्धदिग्भागे शूर्भागारमण्डले महाधान्यस्योपरि भगवन्तं ॐ भूः राहुग्रहं आवहायामि ॐ भूः राहुग्रहं ॐ राहुग्रहमावाहयामि ॐ भुवः राहुग्रहमावाहयामि ॐ भुवः राहुग्रहमावाहयामि ॐ भुवः राहुग्रहमावाहयामि ओगं सुवः राहुग्रहमावाहयामि ओगुं सुवः राहुग्रहमावाहयामि ओगुं सुवः राहु ओम भूर्भुवस्वः राहु ग्रह मावाहयामि ओम भूर्भुवस्वः राहु ग्रह मावाहयामि ओम भूर्भुवस्वः राहु ग्रह मावाहयामि स्थापयामि पूजयामि स्थापयामि औजयामि स्थापयामि पूजयामि इसी रीति ราโห ग्रहवना आवाहन मार्कोंडो ಅದಕೆಲ್ಲ షోడಶೋಪಚಾರ పూಜೆಯನ್ನು ಯತಾ ಶಕ್ತಿ ಮಾಡೋ ಓಂ ಶಾಂತಿ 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 ಹೇ ಓಂ ಶಾಂತಿ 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 ಹೇ